कर्नाटक राज्ये मैसूरु समीपे केआर नगर इति स्थाने विख्यातं किंचन मठं एडतोरे मठ इति कथ्यते। श्री योगानंद सरस्वती मठः इति। तस्य मठस्य पीठाधीश्वराः एते। 30 वर्षपूर्वं तेषां पीठारोहणं जातं। शृंगेर्यां जगद्गुरु श्री भारती तीर्थ महास्वामिनां आशीर्वादेन शृंगेर्यां तेषां संन्यास स्वीकारः अभवत्। तदनन्तरम् अद्यावधि निरन्तरं स्वयं अध्ययन अध्यापन अनुष्ठान तपःपराः सन्तः। तेन सह शास्त्र संरक्षणाय शास्त्र प्रचाराय पुनः शांकर तत्वानां प्रचाराय लोकाभिमुखाः सन्तः कार्यं कुर्वन्तः सन्ति। अहं कश्चन सामान्यः जनः, न शास्त्रज्ञः, परन्तु संस्कृत प्रचाराय देशे अटन् भवामि। तदा दृष्टेषु विरलेषु केषुचित् मठाधीशेषु पूज्य शंकर भारती स्वामिनः विशिष्टाः सन्तः केषुचिदेव एतादृशाः सन्ति, तादृशाः ते विराजन्ते। वेदांत भारती इति तेषां किञ्चित् संस्थानमस्ति। तद् वेदांत भारत्याः द्वारा बहुविधाः कार्यक्रमाः क्रियन्ते। यथा तत्र शांकर सप्ताहः इति कश्चन प्रसिद्धः कार्यक्रमः कर्णाटके भवति। शंकर जयंती समये सप्ताहं यावत् राज्ये कर्णाटके अन्यत्र च बहुषु स्थानेषु शांकर तत्त्वानां बोधनाय विविधाः कार्यक्रमाः क्रियन्ते इति सः कश्चन प्रसिद्धः कार्यक्रमः। वेदांत भारती संस्थया बहवः शास्त्र ग्रंथाः संपाद्य प्रकाश्यन्ते। अद्वैत कोशः इति कश्चन अपूर्वः कोशः अपि वेदांत भारती संस्थया प्रकाशितः। बहुशः सः प्रथमः अद्वैत कोशः स्यात्, मया दृष्टेषु सः प्रथमः, अन्यत्र अस्ति वा अहं न जानामि। पुनश्च यथा प्रतिवर्षं भाष्यपारायण कार्यक्रमः भवति मठे। शास्त्र विद्वांसः उपशतं विद्वांसः आगच्छन्ति। संपूर्ण सप्ताहं यावत् संपूर्ण शांकर भाष्य पारायण कार्यक्रमः भवति। सायंकाले तद्विषये व्याख्यानानि भवन्ति। तथैव व्याकरण महाभाष्य पारायणम् इत्यादि एवं विविधाः शास्त्र संगोष्ठ्यः इत्यादि विविध कार्यक्रमाः भवन्ति। एकः अपरः विशिष्टः कार्यक्रमः सौंदर्य लहरी कार्यक्रम अभियानम् इति। शंकराचार्याणां सौंदर्य लहर्याः यत् 100 श्लोकाः सन्ति
तेषां श्लोकानां संगीत सहितं, संगीतं नाम सस्वरं सुंदर गान रूपेण जनाः अभ्यासं कुर्वन्ति। सहस्रशः स्थानेषु लक्षशः जनाः अभ्यासं कुर्वन्ति। तत्पश्चात् सर्वे एकत्र आगत्य सामूहिक रूपेण पारायणं कुर्वन्ति, समर्पयन्ति। सौन्दर्यलहरी समर्पण कार्यक्रमः। उदाहरणार्थं 10 वर्षेभ्यः पूर्वं बेंगळूरुनगरे सपादैकलक्ष महिलाः, सपाद 1 लक्ष महिलाः सामूहिक रूपेण उपविश्य सौन्दर्यलहरीं कंठस्थं कृत्वा पारायणं कृतवन्तः। कश्चन विशिष्टः कार्यक्रमः। एवमेव सौन्दर्यलहर्याः सद्यः गत नवंबर मासे केरले संकल्पः कृतः। तत्रत्य यतिभिः बहुभिः केरले अपि एवं सौन्दर्यलहरी कार्यक्रमः भवेत् इति, परन्तु कोरोना आसीत्। तर्हि ग्रामेषु 1,000 ग्रामेषु प्रतिग्रामं शताधिकजनाः सौन्दर्यलहर्याः अभ्यासं कृत्वा कंठस्थं कृत्वा अनन्तरम् ऑनलाइन माध्यमेन 1 लक्ष जनाः सौन्दर्यलहरी पारायणं कृतवन्तः, समर्पणं कृतवन्तः। पुनश्च द्वितीयवारमपि एवमेव पादोन 2 लक्ष जनानां सौन्दर्यलहरी कार्यक्रमः बेंगळूरु मध्ये पैलेस ग्राउंड्स मध्ये अभवत्। यत्र मान्य प्रधानमंत्री नरेंद्र मोदी महोदयः अपि गत्वा उपस्थितः सन् स्वयं सर्वैः सह अपि सौन्दर्यलहरी पारायणं कृतवान् सर्वैः सह। तदा एव तत्र वेदांत भारती संस्थया स्वामिनां मार्गदर्शने एकं लघु पुस्तकं प्रकाशितम्। शंकराचार्याणां प्रश्नमालिका इति ये 67 श्लोकानां संग्रहः अस्ति, ततः चितानां 37 श्लोकानां विवेकदीपिनी नाम्ना किञ्चित् पुस्तकं प्रकाशितम्। तस्मिन् कार्यक्रमे मान्य नरेंद्र मोदी महोदयस्य द्वारा तस्य लोकार्पणम् अभवत्। पुस्तकं दृष्ट्वा ते प्रभाविताः देहलीम् आगत्य साहित्य अकादेमीं सूचयित्वा 22 भाषासु विवेकदीपिन्याः प्रकाशनं कारितवन्तः। तादृशं बहु सुन्दरं पुस्तकं तत् अर्थसहितं। तदनन्तरं बेंगळूरुनगरे विद्यालयेषु 1,500 विद्यालयेषु छात्राः विवेकदीपिनीं कंठस्थां कृतवन्तः। अर्थमपि तत्र अध्यापकाः तान् बोधितवन्तः। पश्चात् बेंगळूरुनगरे पैलेस ग्राउंड्स मध्ये सपाद 1 लक्ष छात्राः सामूहिकरूपेण एककण्ठेन विवेकदीपिनी श्लोकानाम् अर्थात् प्रश्नमालिकायाः चितानां श्लोकानां समर्पणम् उक्त्वा समर्पणं कृतवन्तः। यस्मिन् मान्य अमित शाह महोदयः अपि उपस्थितः आसीत्। ममापि सौभाग्यमासीत् तत्र तत् श्रोतुम्। अपूर्वं किञ्चन दृश्यम्। एवम् अद्यतनजनाः एतादृशे भौतिक वायुमण्डले अपि सौन्दर्यलहरी माध्यमेन विवेकदीपिनी प्रश्नमालिका माध्यमेन लक्षशः जनाः, लक्षशः युवानः छात्राः कंठस्थं कृत्वा सामूहिक रूपेण एवं वदेयुः, समर्पणं कुर्युः इति दृश्यम् अस्ति किल। संस्कृतस्य शास्त्राणां भारतीय ज्ञान परंपरायाः, आध्यात्मिक परंपरायाः समाजेन सह कीदृशः महान् गरिष्ठ सम्बन्धः अस्ति इति एतेन वयं ज्ञातुं शक्नुमः। एतादृशैः बहुभिः कार्यक्रमैः पूज्य शंकर भारती स्वामिनः
जनेषु आध्यात्मिक जागरण कार्यं निरन्तरं कुर्वन्तः सन्ति। एवं कुर्वन्तः ते इदानीम् अयोध्यायाम् अपि यत्र राममन्दिरस्य निर्माणं जायमानमस्ति तदनतिदूरे शंकराचार्य मंदिरं भवेत् इति संकल्पः कृतः। सा योजना अपि प्रचलति, तद्विषये ते एव वदेयुः। पुनश्च एतत् सौन्दर्यलहरी अभियानं संपूर्ण देशे भवेत् इति एतदर्थं प्रकृतं स्वामिनः भिन्न भिन्न राज्येषु प्रवासं कुर्वन्तः देहलीम् अपि आगतवन्तः। 10 दिनानि इदानीं परश्व 4 दिनाङ्कपर्यन्तं देहल्यामपि भवन्ति। अनन्तरम् उत्तरप्रदेशः, अनन्तरं नेपालम् इत्यादि एवं तेषां प्रवासः अस्ति। देहल्यामपि एवं सौन्दर्यलहरी पठनं पारायणम् अभ्यासः भवेत् इति येन सौन्दर्यलहरी अभियानेन वयं संस्कृतं समाजेन सह योजयितुं शक्नुमः। पुनः संस्कृत माध्यमेन आध्यात्म माध्यमेन जनजागरणं कर्तुं शक्नुमः। तर्हि वयं निवेदितवन्तः स्वामिनां श्रीचरणानां सकाशे यत् अत्रापि आगत्य अस्माकमपि अनुग्रहः कर्तव्यः इति। मान्य कुलपति महोदयानाम् अपि विशेष निवेदनमासीत् श्रीचरणाः अत्र आगच्छेयुः इति। ते अंगीकृत्य अत्र आगतवन्तः इति एतदस्माकं परमं सौभाग्यम्। अस्माकं सर्वेषां प्राध्यापकानाम् अध्यापकानां छात्राणां सर्वेषां परतया अहं स्वागतं व्याहरामि। किञ्च अत्र उपस्थितानां मान्य मुरली मनोहर पाठक महोदयानां, श्री रमेश कुमार पांडे महोदयानां तथा तत्र महोदयानां भवतां सर्वेषामपि अहम् अत्र हार्दं स्वागतं व्याहृत्य मम स्वागतवचनेभ्यः विरमामि। नमो महान्तः धन्यवादाः। सुचारुपरिचयः कारितः। वस्तुतः मम तावत् एकेनैव परिचयेन एते कीदृशाः इति वयं ज्ञातुं शक्नुमः। यतोहि शृङ्गगिरिस्थपीठाधीशाः अधुना विराजन्ते महाराजाः राजानः श्री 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 भारततीर्थस्वामिनः। तेभ्यः सकाशात् एते दीक्षिताः इत्युक्ते ते एतादृशान्येव एतादृशकर्मणि नियुङ्क्ते। अतः एकेनैव परिचयेन एतेषां तावत् वैदुष्यं कीदृशं भवति इति वयं ज्ञातुं शक्नुमः। तदनु एतेषां पूज्यश्रीचरणानां सम्माननं भवति। अतः अस्माकं कुलपतयः, अस्माकं उपकुलपतयः इति वक्तुं शक्नुमः। यतोहि कुलपति समीपे उपविष्टाः सन्ति। कुलपतिचराः अस्माकं सुहृद्वर्याः, सुनामधन्याः शास्त्रिणः, ते सर्वे कृपया आगत्य तत्र आचार्याणां सम्मानं कुर्वन्तु इति निवेदयामः वयम्। एकैकशः अधुना हेगडे कृष्ण हेगडे महोदयाः दिनेश हेगडे महोदयाः सम्प्रार्थ्यन्ते। ते आगत्य आचार्याणां बिरुदान् इत्यादीन् कृपया कुर्वन्तु। अस्तु। ओम राजाधिराजाय प्रसख्य साहिने नमो वयं वै श्रवणाय कुर्महे तस्मेकामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु मेराय वै श्रवणाय महाराजाय नमः पर्याप्त्या अनन्तरायाय सर्वस्तोमोऽतिरात्रमुत्तममहद्भवति सर्वस्यात्ते सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं जयति
चरणं पवित्रं विगतं पुराणं येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूताहति पाप्मानमरादिन्दरेमा यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। अधुना श्रीचरणानाम् अनुग्रहभाषणार्थं श्रीचरणाः सम्प्राप्यन्ते। यत्ते स्वकीय अनुग्रहभाषणेन अस्मान् अनुगृह्णन्तु आशीर्वचांसि प्रयच्छन्तु इति श्रीचरणाः श्री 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 भारती महास्वामिनः। श्री शंकर भगवत्पादानाम् उपदेशान् स्वीकृत्य जनानां हृदये आध्यात्मिक जागृतिः आनेतव्या इति धिया वेदांत भारती गत 20 वर्षेभ्यः कार्यं कुर्वती आगतवती। जनाः पृच्छन्ति कुतो वा अयम् उपक्रमः, यतोहि उपदेशाः अन्यैः अपि उत्तमाः उपदेशाः दत्ताः। तत्रापि स्तोत्राणि विशिष्य वयं स्वीकृत्य सामान्यानां समीपं गच्छन्तः स्मः। स्तोत्राणि अपि बहूनि सन्ति, पुराणेषु अपि सन्ति। अन्येपि महात्मानः स्तोत्राणि रचितवन्तः, उत्तमानि पवित्राणि स्तोत्राणि सन्ति। वेदान्तभारती किमर्थं शङ्कराचार्याणां विशेषतः स्तोत्रं तत्र पाठयितुम् उद्युक्ता इति प्रश्नः भवति। तत्रापि ललितासहस्रनाम, विष्णुसहस्रनाम एवं नाम सहस्रनाम्नां श्लोकद्वारा ये पारायणादिकं कुर्वन्ति तेषां तु अवश्यम् अयं प्रश्नः भवत्येव। यतोहि सहस्रनाम्नः अपि अत्यन्तं महत्त्वं वर्तते अस्माकं संस्कृतौ। पुनः तदुपरि सौन्दर्यलहरी वा भवतु अथवा अन्यानि स्तोत्राणि वा भवन्तु, ततो वा हितानि भवद्भिः कारणं किमिति अस्माकं विद्वांसः कार्यकर्तारः सर्वे तस्य समाधानमपि वदन्तः आगताः। अथापि समाजे एतत् बोधयितुं महान् यत्नः आवश्यकः। न केवलं सामान्यानां, कदाचित् विदुषामपि अस्मिन् विषये बोधनस्य आवश्यकता दृष्टा। कारणमिदमस्ति, वर्तमानकाले स्तोत्राणां विषये विदुषामपि मनसि स्तोत्रं ये पारायणं कर्तुम् इच्छन्ति ते पारायणं कुर्वन्तु नाम, यतोहि स्तोत्रम् इति तावता एव तृप्ताः सन्ति विद्वांसः। स्तोत्रे विद्यमानं महत्त्वं वयं किञ्चित् विस्मृतवन्तः इव। यद्यपि वेदः ऋग्वेदः केवलं स्तोत्रमयः वयं जानीमः विद्वांसः, तथापि एतादृशानां स्तोत्राणां विषये यदा विचारयामः तैः रचितानि देवताविषयकानि स्तोत्राणि तावदेव। अतः वेदान्तभारत्या स्तोत्राणां विषयेपि तत्र तत्र उच्यमानमस्ति। उदाहरणार्थं श्री शङ्करभगवत्पादानां स्तोत्रं किमर्थं वा वेदान्तभारत्या तत्र हितम् इत्यस्मिन् विषये अहं चित्राणि उदाहरणानि कथयितुम् इच्छामि। श्री शङ्करभगवत्पादाः
केवलं 32 वर्षेषु तत्रापि 16 संवत्सरपर्यन्तम् अध्ययनं ग्रन्थलेखनम् इत्यादिकं श्रूयते। 32 संवत्सरे ते तु केदारप्रदेशे केदारस्थले अवतारं समापितवन्तः। अतः केवलं 16 वर्षाणि तत्र अवशिष्टानि आयुः। तस्मिन्नेव काले अत्यल्पे काले सनातनधर्मस्य पुनः प्रतिष्ठापनदृष्ट्या यत् कार्यं कृतं तत्तु इदानीन्तनैः अस्माभिः सन्यासिनः सन्तोपि अस्माभिः समग्रे देशे बहुवारम् अटनम् इत्यादिकं क्रियते। अनन्तरम् इदानीं सवलत्मपि यथेष्टमस्ति। अथापि वयं तु भगवत्पादैः यत् कार्यं कृतं तस्य कणमात्रमपि वयं कर्तुं न शक्नुमः। न केवलं वयम्, अस्मत्पूर्वजाः अपि केचन समाजदृष्ट्या बहु कार्यं कृतवन्तः, किन्तु साफल्यं न प्राप्तं। किन्तु श्री शङ्करभगवत्पादाः सफलतां प्राप्तवन्तः, सफलाः तस्मिन् इति विषये नास्ति सन्देहः। इतिहासः एव तत् कथयति। तत् कथम् इति तु अस्माभिः चिन्तनीयं खलु। समाजदृष्ट्या, अन्यदृष्ट्या न, समाजदृष्ट्या चिन्तनीयमेव। भगवत्पादाः स्तोत्रेष्वपि केवलम् उपनिषत् सिद्धान्तम्, उपनिषत्सु ये उपदेशाः दर्शिताः तेव विषयाः अत्रापि स्वीकृताः। सर्वेषु स्तोत्रेषु अन्यैः रचितेषु एवमेव इति वक्तुं न शक्यते। किन्तु श्री शङ्कराचार्याः पुराणादिषु उक्तानपि अंशान् स्वीकृत्य उपनिषत्सु ये सिद्धान्तरूपेण उक्ताः तान् विषयान् विशिष्य योजयित्वा एव स्तोत्राणि रचितवन्तः इति तु सर्वदा सर्वकालेष्वपि समाजस्य तद् अनिवार्यम् इत्यत्र नास्ति सन्देहः। वेदानां विषये भगवत्पादाः एव कथयन्ति भाष्ये, वेदं परित्यज्य मनुष्यस्य श्रेयोमार्गदर्शनार्थम् अन्यत् साधनं नास्ति। शास्त्रादिदमेव भवति इति भगवत्पादानां तत्र वाक्यम्। शास्त्रादिदमेव भवति। किं भवति? भगवत्पादाः कथयन्ति इदं समीचीनम् इदम् असमीचीनम् इति विवेकः भवेत् खलु। सः विवेकः शास्त्रादेव, शास्त्रं न वेदः इति भगवत्पादानां प्रतिपादनं। तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितमिति भगवद्गीतायां यः श्लोकः अस्ति तस्य श्लोकस्य भाष्य अवसरे शास्त्रं वेदः इति भगवत्पादः। भाष्ये भगवत्पादः वेदस्य एतावत् महत्त्वं वेदस्य महत्त्वं दर्शयति भाष्ये। एवमेव स्तोत्रेषु अपि भगवत्पादः स्तोत्रम् एवं भवति। सौन्दर्यलहरी इदानीं निर्वहणकालैः विद्वद्भिः आरम्भस्य श्लोकः दर्शितः। आरम्भतः अन्तपर्यन्तमपि भगवत्पादाः सौन्दर्यलहरी स्तोत्रे सर्वत्र उपनिषदां वचनं तत्र योजितवन्तः इति श्लोकस्य अवलोकने अस्माभिः ज्ञायते। एवं व्याख्यातारः अपि तम् अंशं तत्र उल्लिखन्त्यपि। तत्रापि विशेषतः भगवत्पादैः किमुक्तं तद् मया इदानीम् उद्घाटनीयमस्ति। एकात्मभावः सर्वात्मभावः इति अस्माभिः सर्वदा उच्यते। सः सर्वात्मभावः केन प्रकारेण इति तु विचारणीयः। उपनिषत्सु द्विधापि दर्शयन्ति उपनिषदः। एकं तु एकात्मभावः अस्मासु ये प्राणिनः वयं स्मः अथवा मनुष्याः वयं स्मः, अस्माकं मध्ये सर्वात्मभावः कथम् इति तु एकः भागः। अन्यच्च अस्माभिः उपासनार्थं याः देवताः स्वीकृताः तासां देवतानां मध्ये एकात्मभावः सर्वात्मभावः कथम्। द्वयमपि आवश्यकं यः श्रेयः इच्छति। कारणं किम्? उपनिषदः वारं वारं कथयन्ति एकः स एकः। तत्र नास्ति
अन्येषां तत्र अन्येषां देवानां तत्र उपस्थिति अथवा अस्तित्वं नास्ति। देवः एकं सद्विप्रा भूतावदन्ति इत्यादि तु सर्वैः ज्ञातः मन्त्रः। भगवत्पादाः एवम् अंशद्वयमपि स्वस्तोत्रेषु अपि दर्शयन्ति। अतः पारायणकर्तुः हृदये एतस्य द्वयस्यापि विषये यदा समीचीनतया विचारः ज्ञायते तदा तु अवश्यं सः जीवने परिवर्तनम् आनयत्येव। भगवत्पादानां वचनमस्ति तैत्तिरीय उपनिषदि। तैत्तिरीय उपनिषदि मन्त्रः भवति असन्नेव स भवति इति मन्त्रस्य आरम्भः भवति। तत्र भगवत्पादानां भाष्यमस्ति। किमर्थम् उपनिषत् एनम् असाधु इति कथयति? यः परमात्मा अस्ति इति विश्वसिति सः साधुः इति कथयति। कारणं किम्? भगवत्पादानां तत्र व्याख्यानम् एवमस्ति। अयम् असाधुः इति कथने इदं तात्पर्यं श्रुत्याः उपनिषदः। अयं साधुः इति कथने इदं तात्पर्यं। किं तात्पर्यम् इत्युक्ते भगवत्पादानां वचनमस्ति परमात्मा अस्ति इति यः विश्वसिति स तु परमात्मानं प्राप्तुं परमात्मनः ज्ञानार्थं सन्मार्गमेव सः स्वीकरोति। यः परमात्मनः विषयस्य विश्वासः एव न भवति सः कुतो वा सन्मार्गस्य अनुसरणं कर्तुमर्हति। अतः यः सन्मार्गस्य अनुसरणं करोति स तु अवश्यं साधुः भवितुमर्हति। अयं परित्यजति इति कारणतः असाधुः इति कथयति भगवत्पादाः। स्तोत्रेऽपि भगवत्पादाः एनम् अंशं कथं प्रतिपादयन्ति सौन्दर्यलहरी उदाहरणमेव अहं दर्शयितुम् इच्छामि। प्रथमं द्विधापि 30तमः श्लोकः अस्ति स्वदेहोद्भूताभिः ऋणिभिः अणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः। इति प्रार्थनायाः आरम्भः। प्रास्य श्लोकस्य तात्पर्यमिदमस्ति। श्रीविद्यायां रहस्यम् एवं तत्र उक्तमस्ति। राजराजेश्वरी त्रिपुरसुन्दरी सा स्वपरिवार देवताभिः सह तिष्ठति श्रीचक्रयन्त्रे अथवा श्रीविद्या मंत्रे। नवावरणादि पूजा संदर्भे एतत्सर्वं स्पष्टतया ज्ञातुं शक्यते। भगवत्पादाः अस्मिन् श्लोके अस्मिन् स्तोत्रे स्तुतिकरणसन्दर्भे कथयन्ति हे अम्ब भवती परिवार देवताभिः सह या तिष्ठति सा ताः परिवार देवताः काः पृथक् न भवत्याः अपेक्षया पृथक् न भवितुमर्हन्ति किन्तु भवत्याः एव किरणानि तानि। इत्यस्य कोऽर्थः भवती एव अयम् एकः भागः। अनन्तरं भगवत्पादाः कथयन्ति तादृशी भवति अहमिति यः भावयति। द्वितीयपङ्क्तौ भगवत्पादैः स्तुतिः कृता। अहमिति यः भावयति तस्य विषये भगवत्पादः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम् इति कथयति। नाम सः मृत्योः विषये जयं प्राप्नोति। मृत्युञ्जयः भवति सः पारायणकर्ता। कारणं किम्? उपनिषत्सु अहं ब्रह्मास्मि तत्त्वमसि इत्यादि वाक्यानां महावाक्यानां विषये वयं श्रुतवन्तः खलु। स एव अर्थः तदेव तात्पर्यं। सः अंशः भवानी अथवा भगवती अम्ब अहं भवती एव अहम् अस्मि अथवा अहं भवती एव इति भावना यदा क्रियते तदा तु अवश्यं सः जन्मनः साफल्यं प्राप्नोति इति तु उपनिषदां सिद्धान्तः अस्ति। सः सिद्धान्तः अत्र योजितः। एतेन किं भवति? श्रीविद्या विषयेपि एवमेव तत्र शास्त्रे उक्तमस्ति। प्रायः अहं तत्र सर्वे विद्वांसः इति कारणतः अधिकं मया वक्तव्यं नास्ति। वस्तुगत्या श्रीविद्या
योजनं तु शरीरे एव करणीयं साधकेन इति निर्णयः। नाम श्रीविद्यायां ये अंशाः उक्ताः अस्माकं शरीरमेव मनसि कृत्वा एव शास्त्रेण उक्तमस्ति। अतः श्रीयन्त्रम् इत्युक्ते किम् इति पृष्टे शरीरमेव। भगवत्पादाः तम् अंशं स्वीकृत्य अत्र चेतनं यदस्ति अस्माकं शरीरे सा एव राजराजेश्वरी त्रिपुरसुन्दरी। अस्माकं शरीरे अवयवेषु अभिमानिनी देवता अभिमानिन्यः देवताः या भवन्ति ता एव परिवारदेवताः। अतः तत्सर्वं स्वीकृत्य सा देवता अहमेव इति यः भावयति सः मोक्षं प्राप्नोति, मृत्युम् अतिक्रामति इति तु अत्र कथयन्ति। एतेन अस्मासु कथं सर्वात्मभावः इति तु स्पष्टतया भगवत्पादैः प्रतिपादितः। कथम् इति अस्माभिः चिन्तनीयम्। शरीरं तु वयं जानीमः जडम्, अतः शरीरात् भिन्नं किञ्चित् चेतनम् अङ्गीकर्तव्यमेव। तच्चेतनं सर्वत्र समानं, सर्वेषु हृदयेषु सर्वे शरीरेषु समानम् इति सर्वात्मभावः सर्वैः ज्ञातुं शक्यः। न केवलम् उपन्यासद्वारा श्रवणद्वारा अपि तु अनुभवेपि सामान्येनापि वयं सामान्योपि अनुभवितुं शक्नोति इत्यत्र नास्ति सन्देहः। सौन्दर्यलहर्यामेव 390तमे स्तोत्रे भगवत्पादा गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मा हर सहचरी मद्रितनया तुरिया कापि त्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भमयसि परब्रह्म महिषी इति प्रार्थनां कृतवान्। लक्ष्मी इति कथयन्ति, अद्रितनया इति कथयन्ति, सरस्वती इति कथयन्ति। तत्सर्वं विद्वांसः आगमविदः कथयन्ति। अथापि भवत्याः स्वरूपं तुरीयाकापित्वं सच्चिदानन्दस्वरूपिणी अतः परब्रह्म महिषी इति परप्रयोगः कृतः भगवत्पादैः। तत्र देवतानां विषये एकात्मभावः सर्वात्मभावः दर्शितः। उपासनार्थं विद्वद्भिः वेदेन च नानाविधनामानि तत्र दर्शितानि, रूपाणि अपि उक्तानि, नास्ति तु सन्देहः। किन्तु तात्पर्यं तु सत्स्वरूपं चित्स्वरूपमेव इति विषयमपि भगवत्पादाः तस्मिन्नेव स्तोत्रे दर्शयन्ति। अतः द्विधापि एकात्मभावः अथवा सर्वात्मभावस्य द्वैविध्यमपि सर्वत्र योजयित्वा भगवत्पादाः उपदिष्टवन्तः इति कारणतः स्तोत्राणां द्वारा जनानां हृदये एनम् अंशं वयम् आनेतुं शक्नुमः इत्यत्र नास्ति सन्देहः। अन्यच्च एतादृशानां स्तोत्राणां पारायणेन फलमपि स्पष्टं शीघ्रम् इत्यत्र नास्ति सन्देहः। शास्त्रमेव प्रमाणम् इति कारणतः अपि वेदान्तभारती भगवत्पादानां स्तोत्रं विशेषतः स्वीकृतं, वेदान्तभारत्या स्वीकृतमिति वयं तत्र वदामः। भगवत्पादाः तेषाम् अनुग्रहः कथम् इत्यत्र पुनः अहम् उल्लेखितुम् इच्छामि। सर्वत्र वयम् इदानीं श्रद्धां पश्यामः। प्रतिमार्गं देवालयाः भवन्ति, देवालयाः भवन्ति, जनाः गच्छन्ति, सहस्रशः गच्छन्ति, सेवादिकं सर्वं कुर्वन्ति। एतत् सर्वं समाजे वयं पश्यामः। किन्तु समस्याः अपि तथैव सन्ति समाजे। गृहेषु अपि एवमेव। कारणं किं? कारणम् इदमेकमेव। अस्माकं सर्वेषां भावना देवः देवालये वा अथवा अस्माकं गृहे मन्दिरे वा भवति। वयं तु भक्ताः स्मः, अतः अस्माभिः प्रार्थना करणीया, देवस्य अनुग्रहः प्राप्तव्यः इत्येव अस्माकं धारणा, अस्माकं निर्णयः। तदनुगुणं वयं जीवनं यापयन्तः स्मः। अतः देवस्य प्रार्थनां देवमन्दिरे कुर्मः, बहिरागमनानन्तरम् अस्माकं जीवनं यथा पूर्वं भवति। मार्गः कः इति वयं वक्तुं न शक्नुमः, वयं जानीमः, अतः पुनः शब्दैः कथनीयं नास्ति। इति कारणतः
गृहेषु अपि परिस्थितिः अत्यन्तं शोचनीया, समाजेपि एवमेव, नास्ति तत्र सन्देहः। किन्तु यदि देवस्य यस्य देवस्य विषये श्रद्धां प्रकटयामः, सः देवः कीदृशः, सः अस्ति किम्, अस्ति चेत् कुत्र अस्ति, कथमस्ति इति विषये यदि निर्णयः जायते तदा तु अवश्यं मनुष्यस्य जीवने परिवर्तनं भवत्येव, नास्ति तत्र सन्देहः। तद्दृष्ट्या अपि भगवत्पादानाम् उपदेशः अत्यन्तम् अस्माभिः स्वीकारार्हः इति नास्ति सन्देहः। वर्तमानकाले तु सर्वेषां चिन्तनं किम् इत्युक्ते युवकाः एतादृशं विचारं श्रोतुमेव न सिद्धाः। अनन्तरं वयं तु तान् बोधयितुमपि शक्नुमः, कथं वा तेषां श्रद्धा उत्पद्यते, कथम् अस्मान् अनुसरन्ति इति कारणतः समाजस्य परिस्थितिः एवम् इति केषाञ्चित् व्याख्यानं। तत्तु सत्यमेव, नास्ति इति न, किन्तु युवकान् बोधयितुम् अस्मान् क्लेशः कुत्र, तद् अस्माभिः ज्ञातव्यं खलु। बालाः अपि एतद्विषये यथा जानीयुः तथा भगवत्पादैः कथम् उपदेशः कृतः। अहं बेङ्गळूरुनगरे एवं सौन्दर्यलहरी केन्द्रमासीत्, दक्षिणामूर्तिस्तोत्रम् अष्टकमपि तस्मिन् सन्दर्भे अस्माभिः योजितमासीत्। तत्र अनुग्रहभाषणार्थं गतवान्, सर्वे उपविष्टाः, किं 100 जनाः आसन्। पुरतः बालाः उपविष्टाः, लघु बालाः, प्रायः LKG UKG तादृशाः बालाः अपि आसन्। अहं तु आश्रमम् आगत्य बालाः सन्ति, समयः अपि रात्रौ 7:30 प्रायः। अतः प्रथमं बालान् तत्र यथा ते शृणुयुः तथा करणीयं खलु इति एकम्। अन्यत् मया किम् उच्यते तत् तैः ज्ञातव्यं खलु, श्रद्धया उपविष्टवन्तः इति कारणतः प्रथमं बालान् उद्दिश्य मया प्रश्नः पृष्टः। ततः पूर्वम् एका घटना कन्नडभाषया मया तत्र विवृता। घटना एवमस्ति, उदाहरणं भगवत्पादैः तत्र दक्षिणामूर्त्यष्टके 4थे श्लोके उच्यते, नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य चक्षुरादिकर्णद्वारा बहिस्पन्दते इति पङ्क्तिद्वयस्य अर्थः मया कन्नडभाषया उक्तः। बालम् उद्दिश्य अहम् उक्तवान्, पश्यतु, एकम् अन्धकारं युक्तं प्रकोष्ठं भवति, तत्र नानाच्छिद्रैः युक्तः कश्चन घटः पिहितः। घट पिधानानन्तरम् एकं बहिस्तात् कञ्चित् आहूय अत्र प्रकोष्ठे किमपि दृश्यते किम् इति पृच्छति चेत् सः किं कथयति, सत्यं दृश्यते इति कथयति। अरे, अन्धकारे प्रकोष्ठे कथं घटः दृश्यते? सः कथयति, नैव छिद्रद्वारा प्रकाशः आगच्छति खलु, अतः घटः दृश्यते। घटे किमस्ति? घटे अस्ति दीपः, प्रकाशः अस्ति इति सः कथयति। कथं कथयति इति पृच्छति। घटः प्रकाशं न ददाति, छिद्रमपि प्रकाशं न ददाति। इदानीं प्रकाशः छिद्रद्वारा आगच्छति चेत् अन्तः घटे दीपः प्रकाशः भवेदेव इत्यत्र नास्ति सन्देहः इति कथयति सः। एनम् उत्तरम् अहम् उक्तवान्, बालं पृष्ट्वा बालः एव उक्तवान्। अनन्तरं मया उक्तं, भगवत्पादः एतदुदाहरणं स्वीकृत्य शरीरमेव घटः, अत्र शरीर नाम घटे छिद्राणि नाम अस्माकम् इन्द्रियाणां स्वातन्त्र्यं नास्ति, स्वतन्त्रं किञ्चित् कार्यं कर्तुं न शक्नुवन्ति। जडम् इन्द्रियं जडम् इति कारणतः इदानीं मम नेत्रं कार्यं करोति चेत्, मम नासिका कार्यं करोति, मम रसना इदानीं कार्यं करोति, हस्तः कार्यं करोति चेत् तत्र किञ्चित् अन्तः भवेत् खलु। छिद्रद्वारा प्रकाशः यदि आगच्छति, अन्तः प्रकाशः भवेदेव इति यथा निर्णयः, एवं शरीरस्य विषये सर्वाणि इन्द्रियाणि कार्यं कुर्वन्ति चेत् अन्तः कारयिता कश्चित् अथवा कारयिता किञ्चित् चेतनं भवेदेव इत्यत्र नास्ति संशयः। भगवत्पादः कथयन्ति, अतरेव चेतनं दक्षिणामूर्तिः, तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तिः। अरे, एतादृशस्य चेतनस्य विषये मम विश्वासः नास्ति इति कथं को वा कथयति?
कोऽपि कथयितुं नार्हति, न केवलं कथयितुं नार्हति, अवश्यं तस्य श्रद्धा परिपूर्णा भवति, आधिक्यं न। तदा जीवने परिवर्तनम् आयाति, युवकोऽपि अङ्गीकुर्यादेव, नास्ति तत्र सन्देहः। भगवत्पादाः हरिमीडे हरिस्तुतिः इति भगवत्पादानाम् अत्यन्तं प्रसिद्धं स्तोत्रं, तं संसारध्वान्तविनाशं हरिमीडे इति कथयन्ति। तत्र तैत्तिरीय उपनिषदः अंशं स्वीकृत्य को ह्येवान्या आत्मनि न स्यादयमेषः ह्येवानन्दः प्राणिति चापादिति चेति इत्यस्तित्वम् उपपत्त्या एषा श्रुतिः कथयति इति कथयति भगवत्पादः। तं संसारध्वान्तविनाशं हरिमीडे इति स्तुतिः भगवत्पादः। सरलतया अत्र स्तोत्रे भगवत्पादः उपनिषदः अंशं योजितवन्तः। सर्वे वयं जानीमः, बालोऽपि अवगच्छति, सर्वे अवगन्तुं प्रभवन्ति। अनञ्च इदानीन्तनभाषायां वयं वदामश्चेत् सैन्टिफिक् आधुनिकविज्ञानमपि अङ्गीकुर्यादेव। किं कथयति उपनिषदपि तम् अंशं स्पष्टतया, वाक्यमपि तथैव अस्ति, उपनिषदपि मन्त्रः अपि एवमेव अस्ति। भगवत्पादः शरीरं तु यदा श्रान्तं भवति विश्रान्तिम् अपेक्षते, इन्द्रियाणि अवश्यं विश्रान्तिम् अपेक्षन्ते। वयं सर्वे जानीमः, रात्रौ सर्वे सुषुप्तिं यदा गच्छामः, किन्तु तस्मिन् काले प्राणः एकः एव तिष्ठति। अरे कः नियामकः इति प्रश्नः, कः नियामकः? तर्हि इदानीं न, जन्मनः आरभ्य, एवं जन्मः तदपूर्वमस्ति किन्तु तत्परित्यागः, जन्मनः आरभ्य एतत् क्षणपर्यन्तमपि प्राणः एकः एव विश्रान्तिं विना निरन्तरं कार्यं करोति इत्यत्र कोऽपि नियामकः भवेत् खलु। सैन्स् अपि अङ्गीकुर्यादेव, कारणेन विना कार्यं कथं भवितुमर्हति। वयं योगानं बोधयितुं शक्नुमः, केवलं बोधयितुं शक्नुमः, सर्वे अन्तरङ्गं गच्छन्ति। तदा एतादृशान् विचारान् वयं यदा उपस्थापयामः, अन्तरङ्गमेव गच्छन्ति, अन्वेषणं कुर्वन्ति, अनन्तरं निर्णयं कुर्वन्ति, तदा तु परिवर्तनं भवति। भगवत्पादाः स्वस्तोत्रेषु एतादृशान् अंशान् तत्र योजयित्वा उपदेशं कृतवन्तः इति कारणतः वेदान्तभारती समाजं प्रति भगवत्पादानां स्तोत्रं वयं पठामश्चेत् समाजे, व्यक्तीनां जीवने समाजे परिवर्तनम् आनेतुं शक्नुमः इति विश्वासेन वयं पाठयन्तः स्मः इति सर्वत्र वयं वदामः। केवलं भगवत्पादाः एतावता न तृप्ताः इत्यत्र नास्ति सन्देहः। सौन्दर्यलहरी स्तोत्रं पश्यामश्चेत् सर्वेषाम् अपेक्षा भवति, जीवने यानि कष्टानि आगच्छन्ति तानि कष्टानि दूरीकर्तव्यानि, कामनाः या भवन्ति, इच्छाः या भवन्ति तासां पूर्णमपि करणीयं भवति। एतदर्थमपि स्तोत्रेषु भगवत्पादाः विशेषानुग्रहं कृतवन्तः। अहं सर्वदा स्मारयामि कनकधारास्तोत्रविषये। भगवत्पादाः बाल्ये अत्यन्तम् आढ्याः आसन्, भवन्तः प्रायः सर्वे जानन्ति चरित्रम्। अथापि भिक्षाटनसन्दर्भे कस्याश्चित् दरिद्रमहिलायाः भिक्षादानसन्दर्भे आमलकं सा यदा दत्तवती, तस्याः दारिद्र्यं दृष्ट्वा भगवत्पादाः किञ्चित् धनं दातुम् अर्हन्ति स्म साहाय्यरूपेण, किन्तु भगवत्पादैः धनं न दत्तं। तत्स्थाने अंगं हरेः पुलकभूषणमाश्रयन्ति इति कनकधारास्तोत्रं रचितं भगवत्पादैः। तद्वारा सुवर्णवृष्टिः तत्र आनीता। एतत् अन्यैः अपि कर्तुं शक्येत, किन्तु भगवत्पादानाम् अनुग्रहः लोकाय कीदृशः इत्युक्ते इदानीमपि वयं धनम् इच्छामश्चेत् कनकधारास्तोत्रं पारायणं कुर्मश्चेत् धनं प्राप्नुमः खलु, अनुभवे अस्ति खलु। अयं कीदृशः उपकारः समाजाय। वयं तु दानं कुर्मः, तत्तत् काले आवश्यकं दानं कुर्मः, तावदेव अस्माकं, किन्तु भगवत्पादाः तथा न, सर्वकालेषु सर्वेषामपि अनुकूलाय भवतु इति यद्यपि धनं दत्त्वा साहाय्यं कर्तुं शक्ताः भगवत्पादाः, तं मार्गं परित्यज्य स्तोत्राणि दत्तवन्तः। भवतु सर्वेषाम्
एकेपि चेदपि भविष्यत्काले तस्य प्रयोजनं कुर्वन्ति सौन्दर्यविषये सौन्दर्यस्तोत्रं शतश्लोकेष्वपि प्रत्येकं श्लोकं वयं पश्यामश्चेदपि बीजाक्षराणि श्रेष्ठानां मन्त्राणां बीजाक्षराणि तत्रापि श्रीविद्या मन्त्रस्य बीजाक्षराणि परिवारदेवतानां मन्त्राणां बीजाक्षराणि तु सर्वेषु श्लोकेषु विराजन्ते इति कारणतः यं कमपि श्लोकं वयं पठामश्चेत् पारायणं कुर्मश्चेदपि नानाविधफलानि वयं प्राप्नुमः न एकं फलं यथा मन्त्रजपस्य फलं वयं प्राप्नुमः तादृशः अनुग्रहः सौन्दर्यः अहम् उदाहरणार्थं वक्तुमिच्छामि भवानि त्वं दासे मयि वितर दृष्टिं सकरुणामिति 22तमः श्लोकः अत्र श्लोकं पश्यामश्चेत् भगवत्पादः प्रार्थनायामस्ति दासः अहमस्मि हे अम्ब मयि करुणां दर्शयतु भवती अनुग्रहं करोतु इति तावदेव सङ्ग्रहः तावदेव किन्तु एनं श्लोकं वयं पठामश्चेत् वैराग्यं प्राप्तुं शक्नुमः न केवलं वैराग्यं सायुज्यं भगवत्पादः श्लोके तदैव त्वं निज सायुज्यम् इत्येव भगवत्पादाः कथयन्ति उत्तरार्धे अनन्तरम् एनं श्लोकं ये पठन्ति तेषां सम्पदायाति यथेष्टं धनम् आवश्यकं चेत् वयं प्राप्तुं शक्नुमः कारणं किमित्युक्ते तत्र भुवनेश्वरी बीजाक्षराणि भगवत्पादैः योजिताः न केवलं भवानि त्वं दासे श्लोकपारायणेन धनं वा अथवा सायुज्यपदवीं वा वयं प्राप्नुमः अन्यानपि फलानि सर्वेषु श्लोकेषु अनेक भगवत्पादैः सौन्दर्यहर्यादि स्तोत्रेषु सर्वत्र समाजः एव तेषां पुरतः आसीत् इति नास्ति सन्देहः सौन्दर्यहरिस्तोत्रे भगवत्पादः प्रार्थना एव अस्ति धुनोतु ध्वान्तं नः इति प्रार्थयन्ति धुनोतु मम इति न धुनोतु ध्वान्तं यथा मन्त्रेषु भद्रं कर्णेभिः शृणुयामदेवाः इत्यादि मन्त्रेषु सर्वत्र वयम् एकवचनं कुत्रापि द्रष्टुं न शक्नुमः खलु सर्वत्र मन्त्रेषु वयं पश्यामः तमेव मार्गं भगवत्पादः धुनोतु ध्वान्तं नः तनोतु क्षेमं नः पवित्रीकर्तुं नः तवेदं नः खेदं हरतु मम खेदं हरतु न खेदं हरतु अयं संस्कारः समाजस्य सर्वदा आवश्यकः अन्येषु स्तोत्रेषु वयं सुलभेन एतत् ग्रहीतुं न शक्नुमः भगवत्पादाः श्लोके अयं विशेषः अंशः सर्वत्र दृश्यते सौन्दर्यहर्यान्तरं वदन्ति भगवत्पादाः आराकेशेषु प्रकृतिसरला मन्दहसिते कथयन्ति काव्यं वेदान्तः भक्तिः योगः तन्त्रशास्त्रं यन्त्रशास्त्रं सर्वत्र योजितमस्ति खलु अरालाकेशेषु अराला वक्रता केशेषु भगवत्पादः सौन्दर्यं कथमस्ति अत्र केशेषु सौन्दर्यं यतोहि लक्षणं तत् किन्तु मन्दहसिते हासे भगवत् अम्बायाः हासे वक्रता नास्ति इति कथयन्ति भगवत्पादः अरालाकेशेषु प्रकृतिसरला मन्दहसिते पारायण कर्तुं हृदयम् एवं शुद्धं भवति एतादृशस्तोत्रपठनेन शब्दैः वयं वक्तुं शक्नुमः कारणं किम् स्वयमपि हासं प्रकटयामः मन्दहासं प्रकटयामः अट्टहासं भवति किन्तु अस्माकं मन्दहासे सर्वदा वक्रता एव कारणं किमित्युक्ते रागद्वेषादयः वयं सरलं मन्दहासम् अथवा प्रकृतिसहजं मन्दहासं केवलं शिशवः यदा स्मः तदा एव प्रकटितवन्तः स्याम माता वदेत् अथवा पिता वदेत् तावदेव यदा वयं प्रौढाः जाताः इदानीं तु हासः केवलं कृतकहासः नास्ति सन्देहः किन्तु जगन्मातुः तथा न प्रकृतिसरला मन्दहसिते कारणं किम् उपनिषदः कथयन्ति परमात्मा सदा तृप्तः
आत्मकामः इत्यादि शब्दाः तत्र इत्यादि शब्दाः तत्र दृश्यन्ते। तमंशं मनसि भगवत्पादः अम्ब भवती सदा सन्तोषेण तृप्ता अस्ति इति कारणतः भवत्याः पुनः कृतज्ञता तत्र कथं भवितुमर्हति? अन्ते रागद्वेषादयः न भवन्ति परमात्मनि इति कारणतः भगवत्पादानन्तरं स्तुतिः एवं तत्र दृश्यते। तत्र अन्ते भगवत्पादाः प्रार्थयन्ति एतादृशं सौन्दर्यमस्ति खलु भवत्याः तत्सर्वं जगत्रातुं शम्भोः जयति करुणा काचिदरुणा भगवत्पादानां प्रार्थना। अरे अन्येषु स्तोत्रेषु यत्र कुत्रापि वयं ज्ञातुं ग्रहीतुं शक्नुमः किम्? जगत्रातुं शम्भोः जयति करुणा काचिदरुणा। एवं वा समग्रस्य जगतः रक्षणार्थं भवतु भवत्याः अनुग्रहः भवत्याः करुणा इति प्रार्थयन्ति। वयं जनान् बोधयामः एवं विशेषाः सन्ति इति कारणतः भगवत्पादानां स्तोत्रं पठामः। किन्तु अन्यानि स्तोत्राणि श्रेष्ठानि वयं जीवने अवश्यं रक्षयामः, तेषां प्रसन्नं कुर्मः। तेन सह एतानि स्तोत्राणि योजयामश्चेत् अस्मद्दृष्ट्यापि सम्यक् भवति, समाजदृष्ट्यापि सम्यक् भवति इति कारणतः वेदान्तभारती एनं उपक्रमम् आरब्धवती इति वयं वदन्तः आनन्तः अहं तु अत्यन्तं सन्तुष्टः। लालबहदूरशास्त्री संस्कृतविश्वविद्यालयस्य कुलपतेः एवम् अन्ये प्राध्यापकाः सर्वे सन्तोषेण चित्राणि वाक्यानि भगवत्पादानां स्तोत्रविषये कथयितुम् अवकाशं कल्पितवद्भ्यः भवद्भ्यः सर्वेभ्यः अहं नारायणस्मरणानि अस्मिन् सन्दर्भे कथयामि। अयोध्याविषये श्रीमद्भिः कृष्णशास्त्रीमहोदयैः उल्लेखः कृतः, समयः अधिकः अभवत् इदानीमेव, अतः अहम् अधिकं वक्तुं नेच्छामि। अस्माकम् एवमेव तत्रापि अयोध्यायामपि संशोधन अध्ययनकेन्द्रम् एकं स्थाप्यते। देवालयः भवति। देवालयः यथा अन्यत्र पूजादिकरणार्थं देवालयः भवति तथा अस्माकं कल्पना नास्ति। पूजादिकं भवत्येव, शास्त्रोक्तानुसारेण पूजादिकं भवति, किन्तु तदपेक्षया समाजाय भगवत्पादैः किं कृतम् इति तु यः देवालयं प्रविशति बहिरागमनसन्दर्भे तेन सामान्यरूपेण वा ज्ञातव्यमेव यथा भवेत् तथा तत्र देवालयस्य शिल्परचनादिकं भवति। सा कल्पना अस्माभिः स्वीकृता, अयमेकः अंशः। अनन्तरं संशोधन अध्ययनकेन्द्रेपि मुख्यरूपेण उपनिषत् सिद्धान्तस्य प्रतिपादनार्थमेव तत्र अवकाशः, किन्तु अस्माभिः एव तत्र व्यवस्था इदानीं चिन्तितमस्ति, व्यवस्था चिन्तिता अस्ति। यद्यपि उपनिषत् सिद्धान्तः प्रमुखरूपेण पाठ्यते, किन्तु पूरकरूपेण उपोद्बोधकरूपेण सर्वाणि दर्शनानि, सांख्यदर्शनं भवतु, योगदर्शनं भवतु, अथवा द्वैतदर्शनानि अन्यानि भवन्तु, अथवा जैनदर्शनं, बौद्धदर्शनम् इत्यादि दर्शनानि भवन्तु, सर्वेषां दर्शनानां स्पष्टं तत्र ज्ञानं यः उपनिषत् सिद्धान्तम् अध्ययनं करोति तस्य यथा भवेत् तथा तत्र व्यवस्था कल्पनीया इति एकः अंशः। अपरः अंशः भवन्तः जानन्ति, इदानीं शास्त्रपाठनं तु भवति, उपनिषत् सिद्धान्तस्य पाठनं तु भवति, किन्तु उपनिषत्सु उक्तानि उपासनानि इदानीं दूरं गतानि। उपासनविषये कस्यापि ज्ञानं नास्ति एव, उपासनं तु व्यवहारे नास्ति इत्येव वक्तुं शक्येत, तथा अस्ति परिस्थितिः। अतः अस्माभिः अयोध्यायां क्रियमाणे केन्द्रे उपासनं तु तत्र पाठ्यरूपेण भवेत्, अभ्यासः कारणीयः। कथं वा इदम् उपासनं करणीयम् इति तु तत्र बोधनीयम् इति विषयः अपि तत्र स्वीकृतः। तत्सर्वस्यापि चिन्तनं तु विद्वद्भिः सह अन्ये ये स्वामिनः अनुष्ठानपराः सन्ति, विद्वांसः सन्ति, तेषामपि तत्र सूत्रमादिकं सर्वम् अस्माभिः स्वीक्रियते, क्रमशः सर्वं भवति। किन्तु अयोध्यायां यत् केन्द्रम् इदानीं चिन्तितमस्ति, तत्र एतादृशं चिन्तनं कृत्वा इदानीम् आरम्भविषये चिन्तनं प्रचलति। सौन्दर्यलहरी अभियानविषये, देहलीनगरविषये अपि शास्त्रीमहोदयेन उक्तम्। अहं तु अत्र ये विद्वांसः वयं उक्तवन्तः, भवतां पुरतः एनाम् अपेक्षां प्रकटीकरोमि।
एतादृशस्य स्तोत्रस्य महत्त्वं भवतां परिचिते अथवा भवतां बन्धूनां समीपे यदि सम्भाषणसन्दर्भे भवन्तः कथयन्ति एकः विषयः, अपरः विषयः न एतादृशानि स्तोत्राणि वयं सर्वे पठामः इति यदि बोधयन्ति प्रबोधनं कुर्वन्ति तावत्कालं जनानां श्रद्धा इदानीम् अस्ति वयं कर्णाटके पश्यामः अन्यत्र पश्यामः अतिशीघ्रम् एतादृशानि स्तोत्राणि ते पठन्ति अन्यच्च संस्कृत अध्ययने तेषाम् आसक्तिः उत्पन्ना भवति सर्वत्र वयं पश्यामः ते सर्वे अस्मान् पृच्छन्ति वयं संस्कृतं किञ्चित् ज्ञातुम् इच्छामः एतस्य अर्थः कथमिति ज्ञातुम् इच्छामः अवकाशः आवश्यकः इति तदा अस्माभिः संस्कृतभाषादृष्ट्या एवं भवान् तत्र गच्छतु इति संस्कृतभारतीं वा संस्कृतसंवर्धनप्रतिष्ठानं वा यत्र तेषाम् अवकाशः भवति तत्र वयम् इदानीमेव वदन्तः स्मः अग्रे वयं वदामः एवं परस्परं मिलित्वा यदि कार्यं सर्वत्र कुर्मः अवश्यं शीघ्रं समाजे परिवर्तनं भवति इति अस्माकं विश्वासः तथा तद्दृष्ट्या भवतां सर्वेषां सहकारः अग्रे अपेक्षितः। देहलीनगरे यदा सौन्दर्यलहरी अभियानं शीघ्रमेव आरम्भः भवति अभियानस्य तस्मिन् समये पुनः भवतां सर्वेषां सम्पर्कम् अस्माकं कार्यकर्तारः कुर्वन्ति अवश्यं साहाय्यं यच्छन्ति इति विश्वासेन पुनः सर्वेभ्यः नारायणस्मरणानि कथयन् मम वाक्यानि समापयामि। हर पार्वतीपतये हर हर महादेव सीताकान्तस्मरणं जय जय राम। श्रीदेवी श्री विद्यादेवी किं विराजते अथवा साक्षात् आचार्याः जगद्गुरवः शङ्कराचार्याः विराजन्ते इति अस्माभिः वक्तुमेव न शक्यते स्तोत्ररूपेण, यतोहि तत्र जैमिनीयम् एकं सूत्रमस्ति अर्थैकत्वात् एकं वाक्यं विभागे साकांक्षं चेत् विभागे स्यात् इति वेदानाम् उपनिषदां शास्त्राणां च एकस्मिन् अर्थेव तात्पर्यमस्ति। स्तोत्राण्यपि औपनिषदं प्रतिपाद्यमिदस्ति तदेव स्तोत्राणि अपि प्रतिपादयन्ति इति तैः यत् प्रतिपादितम् अत्यन्तम् अस्माकं विदुषां कृते अत्यन्तम् उपकाराय भवति इत्यत्र न कापि संशीतिः। एतत् सर्वं तावत् संविधीय यदि वयं शास्त्रमित्युक्ते वेदः इति तैः उक्तं। किमर्थं शास्त्रम् अस्माकं कृते भगवता ऋषिमाध्यमेन वा आचार्यमाध्यमेन वा प्रदत्तमित्युक्ते शास्त्रं भूरि निजस्वरूपमतये। तत्र वेङ्कटाद्वरिः अरसानिपाल वेङ्कटाद्वरि इति विश्वगुणानन्दसरस्वती महाकाव्ये कथयति शास्त्रं भूरि निजस्वरूपमतये स्वाराधनार्थं वपुः स्वध्यानाय मनश्च बुद्धिमनगां लब्धुं च तीर्थादिकं तत्त्वान्यप्युपदेष्टुम् उत्तमगुरून् दत्त्वानुगृह्णादिनः संसारे तदभिभ्रमेम यदि किं कुर्वीत सर्वेश्वरः इति साक्षात् तत्र वेङ्कटाद्रि महाकवेः तावदिदं तात्पर्यमस्ति। निजस्वरूप आत्मज्ञानसम्पादनार्थं शास्त्रस्य अध्ययनं यथावत् कर्तव्यं गुरुमुखादिति आचार्याणाम् उपदेशः आदिशङ्कराचार्याणां योऽयम् उपदेशः आसीत् स एव उपदेशः यतैः आचार्यैः श्रीशर्मैः अस्माकं कृते तावत् कृतः इत्यत्र वयं सर्वे भाग्यवन्तः। यतोहि साक्षात् नारायणो देवः कृत्वा मध्यमयिन्तं मग्नान् उद्धरते लोकान् कारुण्यात् शास्त्रपाणिनः। अस्माकम् उपरि ईदृशी करुणा अस्ति भगवतः आचार्यमुखेन अवतारं कृत्वा अस्माकं तावदेव उपदेशादिकं भवति इत्यत्र न कोऽपि संशयलेशः। तदर्थम् अस्माकं विश्वविद्यालयः अत्यन्तं कार्तज्ञं कथं कार्तज्ञं निवेदयितुम् अस्माभिः शक्यते। तत्र शब्दाः एव न भवन्ति। अतः एते आचार्यैः उक्तं वस्तुतः ते एव आचार्याः भवितुमर्हन्ति ये तावत् 14 लक्षणयुक्ताः। कानि तानि 14 लक्षणानि? सिद्धं सत्सम्प्रदाये स्थिरधियम् अनगं श्रोत्रियं ब्रह्मनिष्ठं सत्त्वस्थं सत्यवाचं समयनियतया साधुवृत्त्या समेतं दम्भासूयादिमुक्तं
जितविषयगणं दीर्घबन्धुं दयालुं स्कादित्ये शासितानं स्वबलहितबलं देशिकं विष्णुरीप्सेत् इति आचार्य उक्त आचार्यलक्षण सम्पन्नाः एते आचार्याः तेषां कृते तावत् अस्माभिः कार्तज्ञादिकं यदि निवेद्यते तर्हि तद् कदापि अलं न भवितुमर्हति अतः दण्डवत् प्रणामान् विधाय अधुना अस्माकम् अध्यक्षाः सन्ति अस्माकं विश्वविद्यालयस्य कुलपतयः तान् अनुरुन्धे ते आगत्य अस्मदीयम् अध्यक्षीयं भाषणं कुर्वन्तु इति अध्यक्षाः विश्वविद्यालयस्य कुलपति महोदयाः स्वनामधन्याः पाठकमहोदयाः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। कृष्णात् परं किमपि तत्त्वमहं न जाने। अद्य अस्माकं विश्वविद्यालयम् अमुं पवित्रीकर्तुं दृढीकर्तुं सम्पागताः सम्प्राप्ताः कर्णाटकराज्यस्य एकतमस्य पीठविशेषस्य अधीश्वरत्वं धारयन्तः ज्ञानमूर्तयः शास्त्रमूर्तयः तपोमूर्तयश्च आचार्यपादाः तत्र भवन्तः श्रीमन्तः श्री शंकर भारती महाभागाः अधिमञ्चं विराजमानाः अस्माकं विश्वविद्यालयस्य कुलपतिचराः अग्रजवर्याः आचार्य रमेश कुमार पांडेय महाभागाः तस्य वामपार्श्वे विराजमानाः यद्यपि बहुशो व्यापृताः तथापि अस्माकं विश्वविद्यालयस्यैवाङ्गभूताः आचार्याः चमूकृष्ण शास्त्री महाभागाः कार्यक्रमस्यास्य सूत्रधारत्वं निभालयन्तः तत्र भवन्तः मीमांसा विभागस्य अध्यक्षाः अराबु मुदन महाभागाः पुरतो विराजमानाः विश्वविद्यालयस्य पीठाध्यक्षाः विभागाध्यक्षाः आचार्याः सहाचार्याः सहायकाचार्याः अधिकारिणः कर्मचारिणः तत्र तत्र विशेषेषु कार्येषु संलग्नाः जनाश्च इदानीं भौतिकरूपेण अध्ययनाध्यापनादिकं न क्रियते अतः विद्यार्थिनः अत्र नाहूताः। अद्य श्रीमतां भगवत्पादानां स्वामिवर्याणाम् आगमनेन वयं सर्वे पूता जाता इति नास्त्यत्र संशीति लेशोऽपि विद्यते। एतेषां महात्मनां सम्यक् परिचयः तत्र भवता शास्त्रिवर्येण अस्माकं पुरतः अदाय, किन्तु मन्येऽहं
एतादृशानां महापुरुषाणां परिचयः केवलं स्वरूपदर्शनेनैव भवति। तेषां मुखाग्रदर्शनेनैव तेषां हृदि किं वर्तते, तेषां कार्यं किं वर्तते, तेषां योजना का वर्तते इति सर्वमपि सुविज्ञातं भवत्येव। यतोहि केनचिदुक्तं तत्र भवतः दृष्ट्वैव वच्मि, वदनं प्रसाद सदनं सदयं हृदयं सुधामुचो वाच, करणं परोपकरणं येषां केषां न ते वन्द्याः। इदानीम् अत्रत्यं यत् किमपि वैशिष्ट्यं वर्तते तत् सर्वं वैशिष्ट्यं एतेषु महाभागेषु राराज्यते एव। अतः स्वकीय विश्वविद्यालय पक्षतः बारंबारं स्वकीयं प्रणामाञ्जलिं तत् पादपद्मयोः समर्पयामि। एतेषाम् उपदेशामृतं ज्ञानामृतं एतेषां यानि वचांसि अस्माभिरधिगतानि श्रुतानि श्रुतिपथे आनीतानि तेषां साहाय्येन अस्माकं हृत्स्वपि कश्चन एतादृश एव भावः उदीयात् इति भगवन्तं प्रार्थये। एतैर्महानुभावैः अद्य स्तोत्राणि अधिकृत्य अथ च भगवत्पाद प्रणीत स्तोत्राणि अधिकृत्य अथापि सौन्दर्य लहरीमुरीकृत्य यत् तत्रत्यं निहितं तत्त्वं स्फुटीकृतं तत्कृते महान्तं आनन्दं प्रमोदं च अनुभवामो वयं सर्वे। मान्याः, यदा स्तोत्रस्य कश्चन विषयः समायाति अस्माकं पुरतः तदा कश्चित् स्तोता भवति, काचन स्तुतिः भवति, कश्चित् स्तुत्यश्च भवति। अतः स्तोत्र शब्देन समायातेनैव स्तोत्र स्तुति स्तुत्यानां काचन त्रिपुटी समझायते। एतस्याः त्रिपुट्याः भङ्गः कथं भगवत्पादैः आद्यशङ्कराचार्यैः स्वकीय स्तोत्रमाध्यमेन कृतमिति सम्यक् प्रतिष्ठापितम् एतैः महानुभावैः। स्तोत्रेषु तान्येव वचांसि सन्ति यानि खलु वचांसि वेदेषु उपलभ्यन्ते, उपनिषत्सु उपलभ्यन्ते, सर्वत्र भारतीय परंपरायां भारतीय शास्त्रेषु अपि दरीदृश्यते। वस्तुतः ये के अस्माकं ऋषयो बभूवुः तेषां प्रत्यक्षम् अस्माभिर्न कृतम्, किन्तु एते महात्मानः एते ऋषिस्वरूपाः ये अस्माकं पुरतः सन्ति तान् दृष्ट्वैव अस्माभिः सर्वैरेव अनुमीयते यत् अस्माकं ऋषयः कीदृशाः आसन्। ते तपश्चरन्ति, ते स्वाध्यायं कुर्वते, ते ज्ञानं ददति। एतत् कृते किम् आवश्यकं वर्तते? वेदो वदति भद्रमिच्छन्ति, ते भद्रमिच्छन्ति, समेषां जनानां प्राणिमात्रस्य कृते कल्याणम् ईहन्ते। भद्रमिच्छन्त ऋषयस्तपो दीक्षामुपनिषेदुरग्रे, अग्रे प्रथमे सृष्टा तपो दीक्षा, तपसः आवश्यकता अत्र भवति, दीक्षायाश्चापि आवश्यकता भवति। किं नाम तपः? अनुशासनमिति वक्तुं शक्यते। एते तपश्चरन्ति, तपः आदिशन्ति, तपः उपदिशन्ति च। का नाम दीक्षेति जिज्ञासायां? तत्र ऐतरेय ब्राह्मणस्य प्रथम पंचिकायां प्रथमाध्याये
मुक्तम ऋतम वाव दीक्षा सत्यं दीक्षा तस्मात् दीक्षितेन सत्यमेव वदितव्यम तद वैकल्ये नाश इति। अतः एतेषां किं नाम ऋतं मनसा यथा वस्तु चिंतनं ऋत शब्दा विधेयम वाचा यथा वस्तु कथनम सत्य शब्दा विधेयम तद उभयात्मिका वाक् भवति यतो हि मनः पूर्वरूपं भवति वाक् च उत्तररूपं भवति। एतेषां ऋषीणां मनस्सु यद् आयाति तदेव वाग् रूपेण व्यक्ति भवति। अतः ऋतपूर्वकं ते वदन्ति यत् किमपि उच्चारयन्ति तेषाम् उच्चारणेन समेषां सकलस्यापि लोकस्य च महत् कल्याणम् उपपद्यते। अतः एतेषाम् अत्र अस्माकं विश्वविद्यालये यदागमनं भूतं भवन्तः जानन्ति आद्य शंकराचार्याः स्वकीय पादाभ्यामेव सकलस्यापि भारतस्य भ्रमणं कृतवन्तः तत्र तत्र पीठानां स्थापनां च कृतवन्तः। तामेव सरणीम् अनुसृत्य एते कि महाभागाः इदानीं तत् सौविध्यं नास्ति अत्र बहुपलभ्यते कालाभावः वर्तते तादृशः समयः नास्ति तादृशः कालो नास्ति। अतः तेऽपि अटन्त्येव अहेतुकीं कृपां कृत्वा स्थानविशेषं गच्छन्त्येव गत्वा च तादृशमेव उपदेशं दिशन्ति। अतः अस्मिन्नेव पर्याये अस्मिन्नेव क्रमे ते अत्र देहलीं सम्प्राप्ताः सन्ति। अस्माकं महद्भाग्यं वर्तते यत् शास्त्री महाभागानां माध्यमेन ते अत्रापि सम्प्राप्ताः सन्ति। मन्ये अत्रापि सौन्दर्य लहर्याः पारायणस्य तस्य पाठस्य तस्य स्तोत्र पठनस्य काचन व्यवस्था भविष्यति इति मनसि जायते। अत्रापि भगवत्पादानां वचसाम् अनुगमनेन किञ्चित् द्वैत तत्त्वं प्रतिष्ठाप्यते। यतो हि तत्र त्रिपुटी यदि त्रिपुट्याः खण्डो भवति तत्र भगवत् तत्त्वमेव स्वयमेव उदेति। अतः तादृशस्य भगवत् तत्त्वस्य अत्रापि उदयो भविष्यति इति विश्वसिमि सम्यक् विश्वसिमि। एतादृक् वचोभिः एव पुनः पुनः तत्र भवतां श्रीमतां स्वामिवर्याणाम् आचार्यवर्याणां शास्त्रनिष्ठानां समस्तेषु शास्त्रेषु अवगाहनशीलानां चरणकमलयोः स्वकीयां प्रणति ततिं विनिवेद्य तेषां कृते भूयसो धन्यवादान् दित्सन् विरमामि इति शम्। अध्यक्ष भाषणेन वयम् एतत् अनुभवामः कथं ते सन्तुष्टाः सन्ति इति। वस्तुतः कुलाधिपतीनां ईदृशी सन्तुष्टिः जाता इत्युक्ते कुलस्य तावत् सन्तुष्टिः जाता एव। अत एव तेषां तावत् धन्यवादादिकं विधीर्य अधुना अस्माकं कुलपतिचराः सन्ति अत्र विश्वविद्यालयस्य स्वनामधन्याः पाण्डेय महाभागाः तान् वयं सम्प्रार्थयामः यत् ते आगत्य कृतज्ञताविष्करणं कृपया कुर्वन्तु इति श्रीमन्तः रमेशकुमार पाण्डेय महोदय। सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्परां। निगमागम पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरम्। परम पूज्याः निगमागम पुराण प्रवचन प्रवीणाः
लोक कल्याण कामना कलितान्तःकरणाः अनंत श्री विभूषित श्री चरणाः पूज्य श्री शंकर भारती महास्वामिनः महास्वामी चरणाः सत्रस्यास्य अध्यक्षं कुर्वाणाः अनुशासन प्रशासन कुशलाः प्राच्य प्रतीच विद्योभय समुपासकाः छात्रवत्सलाः वेद वेदांग विद्या विद्योतितान्तःकरणाः श्रीमन्तः अस्माकं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपति महाशयाः डॉक्टर मुरली मनोहर पाठक महाभागाः संस्कृतमेव जेषां जीवनं संस्कृतमेव जेषां स्पन्दनं संस्कृतमेव जेषां श्वसनम् अर्थात सर्वस्वं संस्कृतमेव जेषां वचसा मनसा कर्मणा तपसा च निरन्तरं संस्कृतं प्रति ये संलग्नाः संस्कृत भारत्याः न केवलं संस्थापकाः समुन्नायकाः संस्कृत संवर्धन प्रतिष्ठानस्यापि संस्थापकाः समुन्नायकाः अथ च व्यासिनः पद्मश्री विभूषण विभूषिताः श्रीमन्तः चमुकृष्ण शास्त्री महाभागाः अस्माकं मीमांसकाः परम प्रवीणाः वेद वेदांग शास्त्रेषु निपुणाः प्रवचन धुरीणाः श्रीमन्तः अलाउद्दीन महाभागाः समक्षं विद्यमानाः तत्तच्छास्त्रेषु कृतभूरि परिश्रमाः व्याख्याने नदीष्णाः विविध विषय विद्योतितान्तःकरणाः विभागाध्यक्षाः पीठाध्यक्षाः सहायकाः सह आचार्याः अन्ये च अस्माकं समागताः अन्तेवासिनः गुरुचरणानां बटवः अस्माकं विश्वविद्यालयस्य अधिकारिणः कर्मचारिणः अन्ये सुरभारती समुपासकाः सज्जनाः वस्तुतः विद्यापीठस्य एतत् सौभाग्यम् एवं विधाः आचार्याः प्रायः आगच्छन्ति विश्वविद्यालयम् एतत् पवित्रीकर्तुं विश्वविद्यालयस्य सम्पूर्णे दिल्ली प्रदेशे एतादृशं संस्थानम् अन्यत् नास्ति यद्यपि केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रमुखः कार्यालयः अत्र वर्तते किन्तु आचार्याः तत्तत् स्थलेषु परिसरेषु विद्यन्ते छात्राः तत्र तत्र पठन्ति किन्तु अत्र संस्कृत विद्यायाः सर्वेषु विभागेषु कृतभूरि परिश्रमाः वर्तन्ते इदानीम् अहं सगौरवं वक्तुं शक्नोमि आचार्याः भवतां कृपया अस्माकं विश्वविद्यालये एवं विधाः आचार्याः सन्ति यादृशाः आचार्याः सम्पूर्ण संस्कृत विश्वविद्यालये न सन्ति काशी हिंदू विश्वविद्यालये न सन्ति वस्तुतः एतेषां परम्परा अत्र वस्तुतः विश्वविद्यालयः अस्ति दक्षिणप्रान्तादपि ये केचन उन्नताः ते अत्र समाहूताः प्रतिष्ठिताः सन्ति तथैव उत्तरभारतेपि काशीतः विशेषतः इमे सर्वे आगताः सन्ति आचार्याः अस्माकमपि विलक्षणं सौभाग्यं 27तमे दिनाङ्के भवतां दर्शनं कृतं यदा संस्कृतभारत्याः एकः कार्यक्रमः आसीत् तत्र अहमपि संलग्नः आसम् आचार्याणां प्रवचन कौशलं यादृशम् आसीत् इति भवद्भिः सर्वैः अनुभूतमेव अस्माकं भारतीयानां का परम्परा तत्रापि आद्य शंकराचार्याणां भगवत्पादानां कीदृशं योगदानम् अत्यन्तं स्थिततया सरलया पद्धत्या तत्सर्वं भवद्भिः आचार्यैः प्रतिपादितम् स्तोत्रस्य किं महत्त्वं
वस्तुतः अस्माकं शास्त्रेषु उक्तम् अस्ति श्रवणं प्रथमं श्रवणं मननम् अनन्तरं निधिध्यासनम्। स्तोत्रपरायणे वयं दक्षाः, किन्तु तेषां मननस्य किं फलं भवति? निधिध्यासनं तावत् भवितुं न अर्हति यावत् सम्यक् तस्य मननं न भवति। एतत् सर्वम् अद्य अस्माकं समक्षम् आचार्यैः अत्यन्तं सरलभाषया सर्वं प्रतिपादितम्, सोदाहरणं प्रतिपादितम्। अस्माकं परम्परायाम् अभिनवगुप्तपादाचार्यैः उक्तम् अस्ति, ऊर्ध्वोर्ध्वमारुह्य यदर्थतत्त्वं धीः पश्यति श्रान्तिमवेदयन्ति फलं तदाद्यैः परिकल्पितानां विवेकसोपानपरम्पराणां चित्रं निरालम्बनमेव मन्ये प्रमेयसिद्धौ प्रथमावतारं सन्मार्गलाभे सतिसेतुबन्धे पुरप्रतिष्ठादिविस्मयाय तस्मात् सतामत्र दूषितानि मतानि तान्येव तुषोदितानि पूर्वप्रतिष्ठापित योजनासु मूलप्रतिष्ठा फलमावदन्ति। एषा अस्माकं परम्परा। केनापि कश्चन सन्मार्गः प्रदर्शितः अस्ति, अस्माकं दौर्भाग्यं सन्मार्गः समक्षं वर्तते, तथापि सन्मार्गगामिनां वयं न भवामः। कीदृशः कलेः प्रभावः? अस्माकम् आचार्याणां या सरणी, अस्माकं कुलपति महोदयैः सर्वं सम्यक् प्रतिपादितमस्ति। धन्यवाद ज्ञापन सामर्थ्य असामर्थ्यमपि प्रकाशितमस्ति। वस्तुतः वाचा वक्तुं न शक्नोमि, हृदयेन अनुभवितुमेव शक्नोमि भवतां यः प्रभावः। अनेन खलु प्रभावेण यदि वयं किञ्चित् तत्त्वज्ञाः एवं वशीभूताः, पूर्वजानाम् अस्माकं भगवत्पादानां व्याख्यानेन कीदृशः प्रभावः समाजे तदानीम् अभवत्। अस्माकम् एकस्यां सभायाम् अहम् आसम्, सः सभायाः संयोजकः। सः उक्तवान्, भारतस्य संस्कृतिं ज्ञातुं वयं प्रायः 3 जनान् अवश्यमेव स्मरामः। प्रथमं सः उक्तवान् कबीरं, द्वितीयं गान्धिनं, तृतीयः कः इदानीं विस्मृतः। मया उक्तं भवान् भारतीयः इत्यत्रापि मम संशयः। सत्यम् उच्यते, सः कुपितः जातः। मैं उक्तं भवान् तावत् भगवत्पादानां नामपि न श्रुतं, येषाम् अवदानेन भारतीय संस्कृतिः सुरक्षिता वर्तते। वयं सनातनधर्मावलम्बिनः इदानीमपि भारतीयः, येषाम् अवदानेन तस्य नामपि न श्रुतम्। तत्र व्याख्यानं किमासीत्? उपनिषद् रहस्यमिति तस्मिन् विषये। तस्य पित्रा एकः ग्रन्थः उपनिषद् रहस्यम् इति लिखितवान् आसीत्। तदुपरि कार्यक्रमः। अनन्तरं सः क्षमां तावत् उक्तवान् भवतु, एवमस्ति, मम मनसि एतत् बहुधा आयाति। विद्वांसः ये पठन्ति, शास्त्राभ्यासं कुर्वन्ति, ते जानन्ति, ये संस्कृतिसमुपासकाः सन्ति तेपि जानन्ति। बहवः नागरिकाः प्रबुद्धाः अत्यन्तं सम्पन्नाः, ते भगवत्पादानां यत् अवदानमस्ति, योगदानमस्ति, श्रीमत्शङ्कराचार्याणां ते न जानन्ति। तदर्थम् एतत् नितान्तम् आवश्यकमस्ति। तादृशं तत् केन्द्रम् अथ च अयोध्यायां भवति इति भवतां सङ्कल्पः। अहं चिन्तयामि अयं सङ्कल्पः मम एव अस्ति। तादृशः कश्चित् भावः मम मनसि जायते। सम्पूर्णे भारतवर्षे एव वस्तुतः कर्तव्यं। यद्यपि मठानि सन्ति, ये भक्ताः ते गच्छन्ति, भक्तिमपि कुर्वन्ति, किन्तु यथा यद् विधिना तद् ज्ञातव्यम् अस्ति, प्रचारः करणीयः अस्ति, तेन किं भविष्यति? यः प्रचारकः तस्य तु कल्याणं भवत्येव, किन्तु अन्ये ये सामाजिकाः भारतीयाः सन्ति तेषां कल्याणम्। अतएव लोककल्याणकामनया आचार्यैः यत् प्रोक्तं, यश्च मार्गः उपदिष्टः स मार्गः अस्माकं सर्वेषाम् अस्ति। ये अध्यापकाः तेषां सर्वेषाम् अस्ति। भवतु वयं पाठयामः, केचन वैयाकरणाः भवन्ति, केचन
योगविभागीयाः भवन्ति। लक्ष्यं तु एकमेव अस्ति। अत एव भगवद्गीतायां यदुक्तमस्ति यः शास्त्रविधिमुत्सृज्य विद्यते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। उद्देश्यं जीवनस्य किम् अस्ति? वस्तुतः मुक्तिः, सा विद्याया विमुक्तये मुक्तिः एव अस्ति। मुक्तिः किम्? अज्ञानात् मुक्तिः आत्मनः। अस्माकं तावत् अज्ञानं यद् वर्तते तस्य निवारणं कथं भवेत्? अयमेव सरलः मार्गः, स्तोत्रपाठः। आचार्यैः यत् तत्त्वं प्रदर्शितं स्तोत्रे तत् अस्ति। वस्तुतः भगवत्पादानां दृष्टिः का अस्ति? गतवर्षे भवतां निर्देशेन के सतीश महोदयैः अत्रापि दिल्ल्यां स्तोत्रपाठस्य स्तोत्रमहत्त्वस्य कश्चन उपक्रमः कृतः। तत् अहमपि किमपि कृतवान्। JNU मध्ये ममापि व्याख्यानं भगवत्पादानां स्तोत्र साहित्य विषये कृतम्। अस्माकं विश्वविद्यालयस्य अनेके आचार्याः तत्र संलग्नाः आसन्। ते कृतवन्तः। अथ च भवताम् अनुग्रहपत्रमपि अस्माभिः लब्धं तत्र। तर्हि अस्माकम् अयं सङ्कल्पः अस्ति, अस्मिन् कार्यक्रमे भवन्तः सर्वे सम्मिलिताः भवन्ति इति आचार्याणां उपदेशः वर्तते। आचार्याः भवतां कृते कीदृशः अस्माकं कृतज्ञभावः भवतु। एका प्रार्थना अस्ति, यदा कदापि दिल्ल्याम् आगच्छन्ति अवश्यमेव अत्र आगच्छन्तु। एतत् भवतामेव स्थानम्। अस्माकम् अधीशाः खलु भवन्तः एव। अस्माकं परम्परा भवदीया वर्तते। तथापि एतद् मम कर्तव्यं भवतां चरणे विलसतु। भवन्तः कृपां कुर्वन्तु। अनेन खलु वयं धन्याः भवामः। धन्यवादस्य का परम्परा, वयं धन्याः भवामः। आचार्याः अस्माकं कुलपतयः ये सन्ति, एतादृशम् अवसरं ते कल्पितवन्तः। अवश्यमेव प्रस्तावः चमुकृशास्त्रीमहोदयैः कृतः, किन्तु स्वीकृतिः यावत् न भवति कुलपतिः किमपि तत्र कार्यं विश्वविद्यालये भवितुं नार्हति। अत एव आचार्याः भवतां कृते हार्दिकीं कृतज्ञभावनां प्रकाशयामि। एवं विधाः कार्यक्रमाः अवश्यमेव निरन्तरं भवन्तु। पूर्वमपि आसीत्, किन्तु कोरोना कालः तादृशः वर्तते। सरलमपि कार्यं सहजतया भवितुं न शक्नोति इदानीम्। आचार्याः भवताम् अत्र सन्निधानेन अस्माकम् उत्साहवर्धनं भवति। संस्कृतविषये भवतु, संस्कृतिविषये भवतु, इमे सदैव तत्पराः उपदिशन्ति, निसङ्कोचम् उपदिशन्ति। एकवारम् अहं स्वकीयं वृत्तान्तम् उपस्थापयामि। अहं पूजायाम् आसं प्रातःकाले यदा पूजापाठः भवति तदानीं कस्यचित् दूरवाणी आगच्छति, न स्वीकरोमि। मध्ये एतेषां दूरवाणी आगता। अहं स्वीकृत्य वार्तालापं कृतवान्। अनन्तरं मम पत्नी वदति, भवान् एवं कथं कृतवान्? प्रातः स्मरणे प्रायः दूरवाणीं न स्वीकरोति, भगवत्पूजायां भवान् भवति। मया उक्तम्, इमे चमुकृशशास्त्रिणः आसन्। न जानामि, सा उक्तवती, इमे संस्कृतस्य भगवन्तः सन्ति। भगवान् संस्कृतस्य कश्चित्। अहं जाने, वस्तुतः मम जन्म संस्कृतकुले जातम्। अस्माकं जीवनं संस्कृताय अस्ति, किन्तु कीदृशी स्थितिः आसीत्, कुत्रापि संस्कृतमाध्यमेन न पठनं न पाठनं। बहवः निन्दकाः संस्कृतस्य इतस्ततः मिलन्ति भ्रमन्ति, किन्तु एतेषां तावत् प्रभावात् संस्कृतभारत्याः संयोजनेन इदानीं संस्कृतस्य यः प्रभावः दृश्यते, अयमपि शब्दः लघीयानेव वर्तते एतेषां कृते। तादृशाः इमे सन्ति चमुकृशशास्त्रीमहोदयाः। तर्हि भवतां कृते भूयः धन्यवादं विज्ञापयामि। अनन्तरं तावत् अस्माकं संयोजकाः सञ्चालकाः राममुदल महोदयाः, ते अत्यन्तं कुशलतया कार्यक्रमस्य संयोजनं कृतवन्तः। सर्वैः सह सम्पर्कं विधाय अहं जाने योजकस्तत्र दुर्लभः। अर्थात् योजना कार्यं यद् भवति तत् कठिनं भवति। तथापि गुरुचरणानां कृपया
तेषां सन्निधानेन एतत् सर्वं सम्यक् जातमस्ति। तथापि भवन्तोऽपि धन्यवाद पात्राणि सन्ति इति अस्माकं कर्तव्यमस्ति। अन्य आचार्याः अहं जाने यद्यपि आन्लैन् द्वारा पाठ्यक्रमः इदानीं प्रचलति, तेषां आचार्याणां तत्र विनियोगः वर्तते, कक्षा अस्ति, तानि पाठ्यक्रमाणि सम्पाद्य भवन्तः अथवा तत्तत् कार्यम् अपूरयित्वापि अत्र उपस्थिताः सन्ति। अत एव भवन्तः सर्वे धन्यवादार्हाः सन्ति। अहम् अनेन खलु प्रकारेण स्वकीयं धन्यवाद ज्ञापनम् अत्रैव परिसमाप्य विरमामि। धन्यवादाः। अस्माकं कुलपति महोदयैः आज्ञा प्रदत्ता झटिति मया एतेषां कृते दूरवाणी कृता। सर भवतां सान्निध्ये एतद् भवति इति, मम सान्निध्यं मास्तु कृतज्ञताविष्करणं करोमि इति तैः उक्तम्। यतोहि आचार्याणां सन्निधौ तावत् सान्निध्यं तावत् औचित्यं न भजते इति तैः उक्तम्। अतः कृतज्ञतां दत्तवतां श्रीमतां पाण्डे महोदयानामपि हार्दिकं धन्यवादं निवेदयामः। तदनन्तरं शान्तिपाठः भवति। कृपया सर्वे अत्र शान्तिपाठकर्मार्थं ये आहूयन्ते, कृपया भवन्तः एवढे महोदय शान्तिपाठः अधुना। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ।